भवति जायमानः जायमानोऽह्नाम् अह्नाम् केतुः केतुरुषसाम् उषसामेति एत्यग्रे अग्र इत्यग्रे भागम् देवेभ्यः देवेभ्योऽपि विदधाति दधात्यायन् आयन् आयन्नित्यायन् प्रचन्द्रमाः चन्द्रमाः शिरति दीर्घम् दीर्घमायुः आयुरित्यायुः अग्निरिव आदित्या इव तेजो भव विष्णुरिव श्रीमान् भव ब्रह्मायुरायुर्भव आयुरायुर्भव धान्यम् धनम् पशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः कानिपाकनिवासाय कामितार्थप्रद।